अथ श्री गणेशाष्टकम्। अविद्यानिहन्त्रेषु विद्याप्रदात्रे नमो विघ्नहन्त्रे सदानन्ददात्रे उमाकान्तपुत्राय विघ्नान्तकाय नमस्ते नमस्तेऽन्तरायान्तकाय नमो भालचन्द्राय सिद्धिप्रदाय चिदानन्दरूपाय दुःखान्तकाय अनन्ताय शान्ताय नागान्तकाय नमस्ते नमस्तेऽन्तरायान्तकाय नमस्ते भवानी सुपुत्राय नित्यं नमस्ते सदा भक्तिचितार्तिनाशिन् नमस्ते प्रभु ज्ञानदात्रे नमस्ते नमस्ते मनोवाञ्छितानन्ददाय सुदुर्वाङ्कुरे रक्तपुष्पे लसन्तं सदा मोदकैर्मोदमानं गजास्यं समीपत्रतुष्टं सुगन्धप्रियं त्वां भवाम्बोधिमग्नो भवन्तं भजेऽहम्। अनार्थार्तिनाशिन् पुरारातिपुत्र मयूरेश हेरम्बहे दुण्डिराज विनाशाय विघ्नस्य बद्धाञ्जलिस्त्वाम् अहं प्रार्थये भक्तियुक्तो गणेश। त्वदीयाय भक्ताय दत्त्वा वरास्त्वं शुभैराशिभिरक्ष संसारसिन्धौ। हरे सिन्धुरारी दयाब्धे भवाब्धौ निमग्नं विपन्नं जनं पाहि नित्यं। गणेश त्वदीयं पदाब्जं शरण्यं प्रसीद प्रसीद प्रभो पाशपाणे। वरेण्य प्रभो श्रीमदातर्नमस्ते सदा प्रार्थये त्वामहं भक्तियुक्तः। प्रसीद प्रसीद प्रतापार्कदेव प्रसीद प्रसीदैकदन्त प्रभो त्वं। प्रसीद प्रसीद प्रभो विघ्नहर्तः प्रसीद प्रसीद प्रभो वक्रतुण्ड। भुजङ्गप्रयाति निबद्धं मयायु गणेशाष्टकं भक्तियुक्तस्य चित्ते। सदा ध्यायति स्तोत्रमेतत् सधन्यः सुखं शान्तिमात्वाधिगच्छेत् स पुण्यम्। अविद्यानिहन्त्रेषु विद्याप्रदात्रे नमो विघ्नहन्त्रे सदानन्ददात्रे उमाकान्तपुत्राय विघ्नान्तकाय नमस्ते नमस्तेऽन्तरायान्तकाय नमो भालचन्द्राय सिद्धिप्रदाय चिदानन्दरूपाय दुःखान्तकाय अनन्ताय शान्ताय नागान्तकाय नमस्ते नमस्तेऽन्तरायान्तकाय नमस्ते भवानी सुपुत्राय नित्यं नमस्ते सदा भक्तिचितार्तिनाशिन् नमस्ते प्रभो ज्ञानदात्रे नमस्ते नमस्ते मनोवाञ्छितानन्ददाय सुदुर्वाङ्कुरे रक्तपुष्पे लसन्तं सदा मोदकैर्मोदमानं गजास्यं समीपत्रतुष्टं सुगन्धप्रियं त्वां। भवाम्बोधिमग्नो भवन्तं भजेऽहम्। अनार्थार्तिनाशिन् पुरारातिपुत्र मयूरेश हेरम्बहे दुण्डिराज विनाशाय विघ्नस्य बद्धाञ्जलिस्त्वाम् अहं प्रार्थये भक्तियुक्तो गणेश। त्वदीयाय भक्ताय दत्त्वा वरास्त्वं शुभैराशिभिरक्ष संसारसिन्धौ। हरे सिन्धुरारी दयाब्धे भवाब्धौ निमग्नं विपन्नं जनं पाहि नित्यं। गणेशात्वदीयं पदाब्जं शरण्यं प्रसीद प्रसीद प्रभो पाशपाणे। वरेण्य प्रभो श्रीमदातर्नमस्ते सदा प्रार्थये त्वामहं भक्तियुक्तः। प्रसीद प्रसीद प्रतापार्कदेव प्रसीद प्रसीदैकदन्त प्रभो त्वं। प्रसीद प्रसीद प्रभो विघ्नहर्तः प्रसीद प्रसीद प्रभो वक्रतुण्ड। भुजङ्गप्रयाति निबद्धं मयायु गणेशाष्टकं भक्तियुक्तस्य चित्ते। सदा ध्यायति स्तोत्रमेतत् सधन्यः सुखं शान्तिमात्वाधिगच्छेत् स पुण्यम्। अविद्यानिहन्त्रे सुविद्याप्रदात्रे नमो विघ्नहन्त्रे सदानन्ददात्रे। उमाकान्तपुत्राय विघ्नान्तकाय नमस्ते नमस्तेऽन्तरायान्तकाय। नमो भालचन्द्राय सिद्धिप्रदाय चिदानन्दरूपाय दुःखान्तकाय। अनन्ताय शान्ताय नागान्तकाय नमस्ते नमस्तेऽन्तरायान्तकाय। नमस्ते भवानी सुपुत्राय नित्यं नमस्ते सदा भक्तिचितार्तिनाशिन्। नमस्ते प्रभो ज्ञानदात्रे नमस्ते नमस्ते मनोवाञ्छितानन्ददाय। सुदुर्वाङ्कुरे रक्तपुष्पे लसन्तं सदा मोदकैर्मोदमानं गजास्यं। समीपत्रतुष्टं सुगन्धप्रियं त्वां भवाम्बोधिमग्नो भवन्तं भजेऽहम्। अनार्थार्तिनाशिन् पुरारातिपुत्र मयूरेश हेरम्बहे दुण्डिराज विनाशाय विघ्नस्य बद्धाञ्जलिस्त्वाम् अहं प्रार्थये भक्तियुक्तो गणेश। त्वदीयाय भक्ताय दत्त्वा वरास्त्वं शुभैराशिभिरक्ष संसारसिन्धौ। हरे सिन्धुरारी दयाब्धे भवाब्धौ निमग्नं विपन्नं जनं पाहि नित्यं। गणेशात्वदीयं पदाब्जं शरण्यं प्रसीद प्रसीद प्रभो पाशपाणे। वरेण्य प्रभो श्रीमदातर्नमस्ते सदा प्रार्थये त्वामहं भक्तियुक्तः। प्रसीद प्रसीद प्रतापार्कदेव प्रसीद प्रसीदैकदन्त प्रभो त्वं। प्रसीद प्रसीद प्रभो विघ्नहर्तः प्रसीद प्रसीद प्रभो वक्रतुण्ड। भुजङ्गप्रयाति निबद्धं मयायु गणेशाष्टकं भक्तियुक्तस्य चित्ते। सदा ध्यायति स्तोत्रमेतत् स धन्यः सुखं शान्तिमात्वाधिगच्छेत् स पुण्यम्। अविद्यानिहन्त्रे सुविद्याप्रदात्रे नमो विघ्नहन्त्रे सदानन्ददात्रे। उमाकान्तपुत्राय विघ्नान्तकाय नमस्ते नमस्तेऽन्तरायान्तकाय। नमो भालचन्द्राय सिद्धिप्रदाय चिदानन्दरूपाय दुःखान्तकाय। अनन्ताय शान्ताय नागान्तकाय नमस्ते नमस्तेऽन्तरायान्तकाय। नमस्ते भवानी सुपुत्राय नित्यं नमस्ते सदा भक्तिचितार्तिनाशिन्। नमस्ते प्रभु ज्ञानदात्रे नमस्ते नमस्ते मनोवाञ्छितानन्ददाय। सुदुर्वाङ्कुरे रक्तपुष्पे लसन्तं सदा मोदकैर्मोदमानं गजास्यं। समीपत्रतुष्टं सुगन्धप्रियं त्वां भवाम्बोधिमग्नो भवन्तं भजेऽहम्। अनार्थार्तिनाशिन् पुरारातिपुत्र मयूरेश हेरम्बहे दुण्डिराज। विनाशाय विघ्नस्य बद्धाञ्जलिस्त्वाम् अहं प्रार्थये भक्तियुक्तो गणेश। त्वदीयाय भक्ताय दत्त्वा वरास्त्वं शुभैराशिभिरक्ष संसारसिन्धौ। हरे सिन्धुरारी दयाब्धे भवाब्धौ निमग्नं विपन्नं जनं पाहि नित्यं। गणेशात्वदीयं पदाब्जं शरण्यं प्रसीद प्रसीद प्रभो पाशपाणे। वरेण्य प्रभो श्रीमदातर्नमस्ते सदा प्रार्थये त्वामहं भक्तियुक्तः। प्रसीद प्रसीद प्रतापार्कदेव प्रसीद प्रसीदैकदन्त प्रभो त्वं। प्रसीद प्रसीद प्रभो विघ्नहर्तः प्रसीद प्रसीद प्रभो वक्रतुण्ड। भुजङ्गप्रयाति निबद्धं मयायु गणेशाष्टकं भक्तियुक्तस्य चित्ते। सदा ध्यायति स्तोत्रमेतत् स धन्यः सुखं शान्तिमात्वाधिगच्छेत् स पुण्यम्। अविद्यानिहन्त्रे सुविद्याप्रदात्रे नमो विघ्नहन्त्रे सदानन्ददात्रे। उमाकान्तपुत्राय विघ्नान्तकाय नमस्ते नमस्तेऽन्तरायान्तकाय। नमो भालचन्द्राय सिद्धिप्रदाय चिदानन्दरूपाय दुःखान्तकाय। अनन्ताय शान्ताय नागान्तकाय नमस्ते नमस्तेऽन्तरायान्तकाय। नमस्ते भवानी सुपुत्राय नित्यं नमस्ते सदा भक्तिचितार्तिनाशिन्। नमस्ते प्रभो ज्ञानदात्रे नमस्ते नमस्ते मनोवाञ्छितानन्ददाय। सुदुर्वाङ्कुरे रक्तपुष्पे लसन्तं सदा मोदकैर्मोदमानं गजास्यम्। समीपत्रतुष्टं सुगन्धप्रियं त्वां भवाम्बोधिमग्नो भवन्तं भजेऽहम्। अनार्थार्तिनाशिन् पुरारातिपुत्र मयूरेश हेरम्ब हे दुण्डिराज। विनाशाय विघ्नस्य बद्धाञ्जलिस्त्वाम् अहं प्रार्थये भक्तियुक्तो गणेश। त्वदीयाय भक्ताय दत्त्वा वरास्त्वं शुभैराशिभिरक्ष संसारसिन्धौ। हरे सिन्धुरारी दयाब्धे भवाब्धौ निमग्नं विपन्नं जनं पाहि नित्यं। गणेश त्वदीयं पदाब्जं शरण्यं प्रसीद प्रसीद प्रभो पाशपाणे। वरेण्य प्रभो क्षेमदातर्नमस्ते सदा प्रार्थये त्वामहं भक्तियुक्तः। प्रसीद प्रसीद प्रतापार्कदेव प्रसीद प्रसीदैकदन्त प्रभो त्वं। प्रसीद प्रसीद प्रभो विघ्नहर्तः प्रसीद प्रसीद प्रभो वक्रतुण्ड। भुजङ्गप्रयाति निबद्धं मयायु गणेशाष्टकं भक्तियुक्तस्य चित्ते। सदा ध्यायति स्तोत्रमेतत् स धन्यः सुखं शान्तिमात्वाधिगच्छेत् स पुण्यम्। अविद्यानिहन्त्रेषु विद्याप्रदात्रे नमो विघ्नहन्त्रे सदानन्ददात्रे। उमाकान्तपुत्राय विघ्नान्तकाय नमस्ते नमस्तेऽन्तरायान्तकाय। नमो भालचन्द्राय सिद्धिप्रदाय चिदानन्दरूपाय दुःखान्तकाय। अनन्ताय शान्ताय नागान्तकाय नमस्ते नमस्तेऽन्तरायान्तकाय। नमस्ते भवानी सुपुत्राय नित्यं नमस्ते सदा भक्तिचितार्तिनाशिन्। नमस्ते प्रभो ज्ञानदात्रे नमस्ते नमस्ते मनोवाञ्छितानन्ददाय। सुदुर्वाङ्कुरे रक्तपुष्पे लसन्तं सदा मोदकैर्मोदमानं गजास्यम्। समीपत्रतुष्टं सुगन्धप्रियं त्वां भवाम्बोधिमग्नो भवन्तं भजेऽहम्। अनार्थार्तिनाशिन् पुरारातिपुत्र मयूरेश हेरम्ब हे दुण्डिराज। विनाशाय विघ्नस्य बद्धाञ्जलिस्त्वाम् अहं प्रार्थये भक्तियुक्तो गणेश। त्वदीयाय भक्ताय दत्त्वा वरास्त्वं शुभैराशिभिरक्ष संसारसिन्धौ। हरे सिन्धुरारी दयाब्धे भवाब्धौ निमग्नं विपन्नं जनं पाहि नित्यं। गणेश त्वदीयं पदाब्जं शरण्यं प्रसीद प्रसीद प्रभो पाशपाणे। वरेण्यप्रभो क्षेमदातर्नमस्ते। सदा प्रार्थये त्वामहं भक्तियुक्तः। प्रसीद प्रसीद प्रतापार्कदेव प्रसीद प्रसीदैकदन्त प्रभो त्वं। प्रसीद प्रसीद प्रभो विघ्नहर्तः प्रसीद प्रसीद प्रभो वक्रतुण्ड। भुजङ्गप्रयाति निबद्धं मयायु गणेशाष्टकं भक्तियुक्तस्य चित्ते। सदा ध्यायति स्तोत्रमेतत् स धन्यः सुखं शान्तिमात्वाधिगच्छेत् स पुण्यम्। अविद्यानिहन्त्रे सुविद्याप्रदात्रे नमो विघ्नहन्त्रे सदानन्ददात्रे। उमाकान्तपुत्राय विघ्नान्तकाय नमस्ते नमस्तेऽन्तरायान्तकाय। नमो भालचन्द्राय सिद्धिप्रदाय चिदानन्दरूपाय दुःखान्तकाय। अनन्ताय शान्ताय नागान्तकाय नमस्ते नमस्तेऽन्तरायान्तकाय। नमस्ते भवानी सुपुत्राय नित्यं नमस्ते सदा भक्तिचितार्तिनाशिन्। नमस्ते प्रभो ज्ञानदात्रे नमस्ते नमस्ते मनोवाञ्छितानन्ददाय। सुदुर्वाङ्कुरे रक्तपुष्पे लसन्तं सदा मोदकैर्मोदमानं गजास्यं। समीपत्रतुष्टं सुगन्धप्रियं त्वां भवाम्बोधिमग्नो भवन्तं भजेऽहम्। अनार्थार्तिनाशिन् पुरारातिपुत्र मयूरेश हेरम्बहे दुण्डिराज। विनाशाय विघ्नस्य बद्धाञ्जलिस्त्वाम् अहं प्रार्थये भक्तियुक्तो गणेश। त्वदीयाय भक्ताय दत्त्वा वरास्त्वं शुभैराशिभिरक्ष संसारसिन्धौ। हरे सिन्धुरारी दयाब्धे भवाब्धौ निमग्नं विपन्नं जनं पाहि नित्यं। गणेशात्वदीयं पदाब्जं शरण्यं प्रसीद प्रसीद प्रभो पाशपाणे। वरेण्यप्रभो क्षेमदातर्नमस्ते सदा प्रार्थये त्वामहं भक्तियुक्तः। प्रसीद प्रसीद प्रतापार्कदेव प्रसीद प्रसीदैकदन्त प्रभो त्वं। प्रसीद प्रसीद प्रभो विघ्नहर्तः प्रसीद प्रसीद प्रभो वक्रतुण्ड। भुजङ्गप्रयाति निबद्धं मयायु गणेशाष्टकं भक्तियुक्तस्य चित्ते। सदा ध्यायति स्तोत्रमेतत् स धन्यः सुखं शान्तिमात्वाधिगच्छेत् स पुण्यम्। अविद्यानिहन्त्रे सुविद्याप्रदात्रे नमो विघ्नहन्त्रे सदानन्ददात्रे। उमाकान्तपुत्राय विघ्नान्तकाय नमस्ते नमस्तेऽन्तरायान्तकाय। नमो भालचन्द्राय सिद्धिप्रदाय चिदानन्दरूपाय दुःखान्तकाय। अनन्ताय शान्ताय नागान्तकाय नमस्ते नमस्तेऽन्तरायान्तकाय नमस्ते भवानी सुपुत्राय नित्यं नमस्ते सदा भक्तिचितार्तिनाशिन् नमस्ते प्रभु ज्ञानदात्रे नमस्ते नमस्ते मनोवाञ्छितानन्ददाय सुदुर्वाङ्कुरे रक्तपुष्पे लसन्तं सदा मोदकैर्मोदमानं गजास्यं समीपत्रतुष्टं सुगन्धप्रियं त्वां भवाम्बोधिमग्नो भवन्तं भजेऽहम्। अनार्थार्तिनाशिन् पुरारातिपुत्र मयूरेश हेरम्बहे दुण्डिराज विनाशाय विघ्नस्य बद्धाञ्जलिस्त्वाम् अहं प्रार्थये भक्तियुक्तो गणेश त्वदीयाय भक्ताय दत्त्वा वरास्त्वं शुभैराशिभिरक्ष संसारसिन्धौ। हरे सिन्धुरारी दयाब्धे भवाब्धौ निमग्नं विपन्नं जनं पाहि नित्यं गणेशात्वदीयं पदाब्जं शरण्यं प्रसीद प्रसीद प्रभो पाशपाणे वरेण्य प्रभो श्रीमदातर्नमस्ते सदा प्रार्थये त्वामहं भक्तियुक्तः। प्रसीद प्रसीद प्रतापार्कदेव प्रसीद प्रसीदैकदन्त प्रभो त्वं प्रसीद प्रसीद प्रभो विघ्नहर्तः प्रसीद प्रसीद प्रभो वक्रतुण्ड। भुजङ्गप्रयाति निबद्धं मयायु गणेशाष्टकं भक्तियुक्तस्य चित्ते सदा ध्यायति स्तोत्रमेतत् सधन्यः सुखं शान्तिमात्वाधिगच्छेत् स पुण्यम्। अविद्यानिहन्त्रेषु विद्याप्रदात्रे नमो विघ्नहन्त्रे सदानन्ददात्रे उमाकान्तपुत्राय विघ्नान्तकाय नमस्ते नमस्तेऽन्तरायान्तकाय नमो भालचन्द्राय सिद्धिप्रदाय चिदानन्दरूपाय दुःखान्तकाय अनन्ताय शान्ताय नागान्तकाय नमस्ते नमस्तेऽन्तरायान्तकाय नमस्ते भवानी सुपुत्राय नित्यं नमस्ते सदा भक्तिचितार्तिनाशिन् नमस्ते प्रभो ज्ञानदात्रे नमस्ते नमस्ते मनोवाञ्छितानन्ददाय सुदुर्वाङ्कुरे रक्तपुष्पे लसन्तं सदा मोदकैर्मोदमानं गजास्यं समीपत्रतुष्टं सुगन्धप्रियं त्वां भवाम्बोधिमग्नो भवन्तं भजेऽहम्। अनार्थार्तिनाशिन् पुरारातिपुत्र मयूरेश हेरम्बहे दुण्डिराज विनाशाय विघ्नस्य बद्धाञ्जलिस्त्वाम् अहं प्रार्थये भक्तियुक्तो गणेश त्वदीयाय भक्ताय दत्त्वा वरास्त्वं शुभैराशिभिरक्ष संसारसिन्धौ। हरे सिन्धुरारी दयाब्धे भवाब्धौ निमग्नं विपन्नं जनं पाहि नित्यं गणेशा त्वदीयं पदाब्जं शरण्यं प्रसीद प्रसीद प्रभो पाशपाणि वरेण्य प्रभो श्रीमदातर्नमस्ते सदा प्रार्थये त्वामहं भक्तियुक्तः प्रसीद प्रसीद प्रतापार्कदेव प्रसीद प्रसीदैकदन्त प्रभो त्वं प्रसीद प्रसीद प्रभो विघ्नहर्तः प्रसीद प्रसीद प्रभो वक्रतुण्ड भुजङ्गप्रयाति निबद्धं मयायु गणेशाष्टकं भक्तियुक्तस्य चित्ते सदा ध्यायति स्तोत्रमेतत् स धन्यः सुखं शान्तिमात्वाधिगच्छेत् स पुण्यम्। अविद्यानिहन्त्रेषु विद्याप्रदात्रे नमो विघ्नहन्त्रे सदानन्ददात्रे उमाकान्तपुत्राय विघ्नान्तकाय नमस्ते नमस्तेऽन्तरायान्तकाय नमो भालचन्द्राय सिद्धिप्रदाय चिदानन्दरूपाय दुःखान्तकाय अनन्ताय शान्ताय नागान्तकाय नमस्ते नमस्तेऽन्तरायान्तकाय नमस्ते भवानी सुपुत्राय नित्यं नमस्ते सदा भक्तिचितार्तिनाशिन् नमस्ते प्रभो ज्ञानदात्रे नमस्ते नमस्ते मनोवाञ्छितानन्ददाय सुदुर्वाङ्कुरे रक्तपुष्पे लसन्तं सदा मोदकैर्मोदमानं गजास्यं समीपत्रतुष्टं सुगन्धप्रियं त्वां भवाम्बोधिमग्नो भवन्तं भजेऽहम्। अनार्थार्तिनाशिन् पुरारातिपुत्र मयूरेश हेरम्बहे दुण्डिराज विनाशाय विघ्नस्य बद्धाञ्जलिस्त्वाम् अहं प्रार्थये भक्तियुक्तो गणेश त्वदीयाय भक्ताय दत्त्वा वरास्त्वं शुभैराशिभिरक्ष संसारसिन्धौ हरे सिन्धुरारी दयाब्धे भवाब्धौ निमग्नं विपन्नं जनं पाहि नित्यं गणेशा त्वदीयं पदाब्जं शरण्यं प्रसीद प्रसीद प्रभो पाशपाणि वरेण्य प्रभो श्रीमदातर्नमस्ते सदा प्रार्थये त्वामहं भक्तियुक्तः प्रसीद प्रसीद प्रतापार्कदेव प्रसीद प्रसीदैकदन्त प्रभो त्वं प्रसीद प्रसीद प्रभो विघ्नहर्तः प्रसीद प्रसीद प्रभो वक्रतुण्ड भुजङ्गप्रयाति निबद्धं मयायु गणेशाष्टकं भक्तियुक्तस्य चित्ते सदा ध्यायति स्तोत्रमेतत् स धन्यः सुखं शान्तिमात्वाधिगच्छेत् स पुण्यम्। अविद्यानिहन्त्रेषु विद्याप्रदात्रे नमो विघ्नहन्त्रे सदानन्ददात्रे। उमाकान्तपुत्राय विघ्नान्तकाय नमस्ते नमस्तेऽन्तरायान्तकाय नमो भालचन्द्राय सिद्धिप्रदाय चिदानन्दरूपाय दुःखान्तकाय अनन्ताय शान्ताय नागान्तकाय नमस्ते नमस्तेऽन्तरायान्तकाय नमस्ते भवानी सुपुत्राय नित्यं नमस्ते सदा भक्तिचितार्तिनाशिन् नमस्ते प्रभु ज्ञानदात्रे नमस्ते नमस्ते मनोवाञ्छितानन्ददाय सुदुर्वाङ्कुरे रक्तपुष्पे लसन्तं सदा मोदकैर्मोदमानं गजास्यं शमीपत्रतुष्टं सुगन्धप्रियं त्वां भवाम्बोधिमग्नो भवन्तं भजेऽहम्। अनार्थार्तिनाशिन् पुरारातिपुत्र मयूरेश हेरम्बहे दुण्डिराज विनाशाय विघ्नस्य बद्धाञ्जलिस्त्वाम् अहं प्रार्थये भक्तियुक्तो गणेश। त्वदीयाय भक्ताय दत्त्वा वरास्त्वं शुभैराशिभिरक्ष संसारसिन्धौ। हरे सिन्धुरारी दयाब्धे भवाब्धौ निमग्नं विपन्नं जनं पाहि नित्यं। गणेशात्वदीयं पदाब्जं शरण्यं प्रसीद प्रसीद प्रभो पाशपाणे। वरेण्य प्रभो श्रीमदातर्नमस्ते सदा प्रार्थये त्वामहं भक्तियुक्तः। प्रसीद प्रसीद प्रतापार्कदेव प्रसीद प्रसीदैकदन्त प्रभो त्वं। प्रसीद प्रसीद प्रभो विघ्नहर्तः प्रसीद प्रसीद प्रभो वक्रतुण्ड। भुजङ्गप्रयाति निबद्धं मयायु गणेशाष्टकं भक्तियुक्तस्य चित्ते। सदा ध्यायति स्तोत्रमेतत् स धन्यः सुखं शान्तिमात्वाधिगच्छेत् स पुण्यम्। अविद्यानिहन्त्रेषु विद्याप्रदात्रे नमो विघ्नहन्त्रे सदानन्ददात्रे। उमाकान्तपुत्राय विघ्नान्तकाय नमस्ते नमस्तेऽन्तरायान्तकाय नमो भालचन्द्राय सिद्धिप्रदाय चिदानन्दरूपाय दुःखान्तकाय अनन्ताय शान्ताय नागान्तकाय नमस्ते नमस्तेऽन्तरायान्तकाय नमस्ते भवानी सुपुत्राय नित्यं नमस्ते सदा भक्तिचितार्तिनाशिन् नमस्ते प्रभो ज्ञानदात्रे नमस्ते नमस्ते मनोवाञ्छितानन्ददाय। सुदुर्वाङ्कुरे रक्तपुष्पे लसन्तं सदा मोदकैर्मोदमानं गजास्यं शमीपत्रतुष्टं सुगन्धप्रियं त्वां भवाम्बोधिमग्नो भवन्तं भजेऽहम्। अनार्थार्तिनाशिन् पुरारातिपुत्र मयूरेश हेरम्बहे दुण्डिराज। विनाशाय विघ्नस्य बद्धाञ्जलिस्त्वाम् अहं प्रार्थये भक्तियुक्तो गणेश। त्वदीयाय भक्ताय दत्त्वा वरास्त्वं शुभैराशिभिरक्ष संसारसिन्धौ। हरे सिन्धुरारी दयाब्धि भवाब्धौ निमग्नं विपन्नं जनं पाहि नित्यं। गणेशा त्वदीयं पदाब्जं शरण्यं प्रसीद प्रसीद प्रभो पाशपाणि। वरेण्य प्रभो श्रीमदातर्नमस्ते सदा प्रार्थये त्वामहं भक्तियुक्तः। प्रसीद प्रसीद प्रतापार्कदेव प्रसीद प्रसीदैकदन्त प्रभो त्वं। प्रसीद प्रसीद प्रभो विघ्नहर्तः प्रसीद प्रसीद प्रभो वक्रतुण्ड। भुजङ्गप्रयाति निबद्धं मयायु गणेशाष्टकं भक्तियुक्तस्य चित्ते। सदा ध्यायति स्तोत्रमेतत् सधन्यः सुखं शान्तिमात्वाधिगच्छेत् स पुण्यम्। अविद्यानिहन्त्रेषु विद्याप्रदात्रे नमो विघ्नहन्त्रे सदानन्ददात्रे। उमाकान्तपुत्राय विघ्नान्तकाय नमस्ते नमस्तेऽन्तरायान्तकाय। नमो भालचन्द्राय सिद्धिप्रदाय चिदानन्दरूपाय दुःखान्तकाय। अनन्ताय शान्ताय नागान्तकाय नमस्ते नमस्तेऽन्तरायान्तकाय। नमस्ते भवानी सुपुत्राय नित्यं नमस्ते सदा भक्तिचितार्तिनाशिन्। नमस्ते प्रभो ज्ञानदात्रे नमस्ते नमस्ते मनोवाञ्छितानन्ददाय। सुदुर्वाङ्कुरे रक्तपुष्पे लसन्तं सदा मोदकैर्मोदमानं गजास्यं। समीपत्रतुष्टं सुगन्धप्रियं त्वां भवाम्बोधिमग्नो भवन्तं भजेऽहम्। अनार्थार्तिनाशिन् पुरारातिपुत्र मयूरेश हेरम्बहे दुण्डिराज। विनाशाय विघ्नस्य बद्धाञ्जलिस्त्वाम् अहं प्रार्थये भक्तियुक्तो गणेश। त्वदीयाय भक्ताय दत्त्वा वरास्त्वं शुभैराशिभिरक्ष संसारसिन्धौ। हरे सिन्धुरारी दयाब्धि भवाब्धौ निमग्नं विपन्नं जनं पाहि नित्यं। गणेशा त्वदीयं पदाब्जं शरण्यं प्रसीद प्रसीद प्रभो पाशपाणि। वरेण्य प्रभो श्रीमदातर्नमस्ते सदा प्रार्थये त्वामहं भक्तियुक्तः। प्रसीद प्रसीद प्रतापार्कदेव प्रसीद प्रसीदैकदन्त प्रभो त्वं। प्रसीद प्रसीद प्रभो विघ्नहर्तः प्रसीद प्रसीद प्रभो वक्रतुण्ड। भुजङ्गप्रयाति निबद्धं मयायु गणेशाष्टकं भक्तियुक्तस्य चित्ते। सदा ध्यायति स्तोत्रमेतत् स धन्यः सुखं शान्तिमात्वाधिगच्छेत् स पुण्यम्।